श्री महागणपति ध्यानं शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानां एकदन्तमुपास्महे। श्री वाल्मीकि नमस्क्रिय कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। श्री आञ्जनेय नमस्क्रिय गोष्पदीकृतवाराशिं मशकीकृतराक्षसं रामायणमहामालारत्नं वन्दे अनिलात्मजम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयोधमुख्यं श्रीरामदूतं शिरसा नमामि। श्रीमद् रामायणे बालकाण्डे 38 सर्गः सगरपुत्रजन्म। तां कथां कौशिको रामे निवेद्य कुशिकात्मजः पुनरेवापरं वाक्यं काकुत्स्थं यदमब्रवीत्। अयोध्याधिपतिः शूरः पूर्वमासीन्नराधिपः सगरो नाम धर्मात्मा प्रजाकामः स चाप्रजः। वैदर्भदुहिता राम केशिनी नाम नामतः ज्येष्ठा सगरपत्नी सा धर्मिष्ठा सत्यवादिनी। अरिष्टनेमि दुहिता रूपेण प्रतिमा भुवि। द्वितीया सगरस्यासीत् पत्नी सुमतिसंज्ञिता। ताभ्यां सह ततो राजा पत्नीभ्यां तप्तवांस्तपः। हेमवन्तं समासाद्य भृगुप्रस्रवणे गिरौ। अथ वर्षशते पूर्णे तपसा राधितो मुनिः सगराय वरं प्रादात्। भृगुः सत्यवतां वरः अपत्यलाभः सुमहान् भविष्यति तवानघ। कीर्तिं च प्रतिमां लोके प्राप्स्यसे पुरुषर्षभ। एका जनयिता तात पुत्रं वंशकरं तव। 6 पुत्रसहस्राणि अपरा जनयिष्यति। भाषमाणं महात्मानं राजपुत्र्यौ प्रसाद्यतम्। ऊचतुः परमप्रीते कृताञ्जलिपुटे तदा। एकः कस्या सुतो ब्रह्मन् का बहून् जनयिष्यति। श्रोतुमिच्छावहे ब्रह्मन् सत्यमस्तु वचस्तव। तयोस्त्वद्वचनं श्रुत्वा भृगुः परमधार्मिकः उवाच परमां वाणीं स्वच्छन्दोऽत्र विधीयताम्। एको वंशकरो वास्तु बहवो वा महाबलाः कीर्तिमन्तो महोत्साहः का वाकं वरमिच्छति। मुनेस्तु वचनं श्रुत्वा केशिनी रघुनन्दन पुत्रं वंशकरं राम जग्राह नृपसन्निधौ। 6 पुत्रसहस्राणि सुपर्णभगिनी तदा। महोत्साहान् कीर्तिमतो जग्राह सुमतिः सुतान्। प्रदक्षिणं ऋषिं कृत्वा शिरसाभिप्रणम्य च जगाम स्वपुरं राजा सभार्यो रघुनन्दन। अथ काले गते तस्मिन् ज्येष्ठा पुत्रं व्यजायत। असमञ्ज इति ख्यातं केशिनी सगरात्मजं। सुमतिस्तु नरव्याघ्र गर्भतुम्बं व्यजायत। 6 पुत्रा सहस्राणि तुम्बभेदाद्विनिस्मृताः। घृतपूर्णेषु कुम्भेषु धात्र्यस्तान् समवर्धयन्। कालेन महता सर्वे यौवनं प्रतिपेदिरे। अथ दीर्घेण कालेन रूपयौवनवशालिनः। 6 पुत्रसहस्राणि सगरस्याभवंस्तदा। स च ज्येष्ठो नरश्रेष्ठः सगरस्यात्मसम्भवः। बालान् गृहीत्वा तु जले सरव्या रघुनन्दन
प्रक्षिप्य प्रहसन्नित्यं मज्जतस्तान्निरीक्ष्य वै एवं पापसमाचारः सज्जनप्रतिबाधकः पौराणामहिते युक्तः पुत्रो निर्वासितः पुरात् तस्य पुत्रोऽंशुमान् नाम असमञ्जस्य वीर्यवान् सम्मतः सर्वलोकस्य सर्वस्यापि प्रियं वदः ततः कालेन महता मतिः समभिजायत सगरस्य नरश्रेष्ठ यजेयमिति निश्चिता सकृत्वा निश्चयं राम सोपाध्यायगणस्तदा यज्ञकर्मणि वेदज्ञो यष्टुं समुपचक्रमे इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 38 सर्गः। श्रीमद् रामायणे बालकाण्डे 39 सर्गः। पृथिवीविदारणम्। विश्वामित्रवचः श्रुत्वा कथान्ते रघुनन्दनः उवाच परमप्रीतो मुनिं दीप्तमिवानलं श्रोतुमिच्छामि भद्रन्ते विस्तरेण कथामिमां पूर्वको मे कथं ब्रह्मन् यज्ञं वै समुपाहरत्। विश्वामित्रस्तु काकुत्स्थम् उवाच प्रहसन्निव श्रूयतां विस्तरो राम सगरस्य महात्मनः शङ्करस्वसुरो नाम हिमवान् अचलोत्तमः विन्ध्यपर्वतमासाद्य निरीक्षेते परस्परं तयोर्मध्ये प्रवृत्तोऽभूत् यज्ञः स पुरुषोत्तमः स हि देशो नरव्याघ्र प्रशस्तो यज्ञकर्मणि तस्याश्वचर्यां काकुत्स्थ दृढधन्वा महारथः अंशुमान् अकरोत्तात सगरस्य मते स्थितः तस्य पर्वणि तं यज्ञं यजमानस्य वासवः राक्षसीं तनुमास्थाय यज्ञीयाश्वमपाहरत् ह्रियमाणे तु काकुत्स्थ तस्मिन्नश्वे महात्मनः उपाध्यायगणाः सर्वे यजमानमथाब्रुवन् अयं पर्वणि वेगेन यज्ञीयाश्वोपनीयते हर्तारं जहि काकुत्स्थ हयश्चैवोपनीयताम् यज्ञच्छिद्रं भवत्येतत् सर्वेषामशिवाय नः तत्तथा क्रियतां राजन् यथा छिद्रः क्रतुर्भवेत्। उपाध्यायवचः श्रुत्वा तस्मिन् सदसि पार्थिवः षष्टिं पुत्रसहस्राणि वाक्यमेतदुवाचः गतिं पुत्रा न पश्यामि रक्षसां पुरुषर्षभाः मन्त्रपोतैर्महाभागैरास्थितो हि महाक्रतुः तद्गच्छत विचिन्वध्वं पुत्रका भद्रमस्तु वः समुद्रमालिनीं सर्वां पृथिवीम् अनुगच्छत एकैकयोजनं पुत्रा विस्तारमधिगच्छत यावत्तुरगसन्दर्शः तावत् खनत्त मेदिनीं तं चैव हयहर्तारं मार्गमाणाममाज्ञया दीक्षितः पौत्रसहितः सोपाध्यायगणो ह्यहम् इह स्थास्यामि भद्रं वो यावत्तुरगदर्शनम् इत्युक्ता हृष्टमनसो राजपुत्रा महाबलाः जग्मुर्महीतलं राम पितुर्वचनयन्त्रिताः योजनायामविस्तारम् एकैको धरणीतलं बिबिदुः पुरुषव्याघ्र वज्रस्पर्शसमैर्नखैः शूलैरशनिकल्पैश्च हलैश्चापि सुदारुणैः भिद्यमाना वसुमती ननाद रघुनन्दन नागानां वध्यमानानाम् असुराणां च राघव राक्षसानां च दुर्धर्षः सत्त्वानां न्यनदोऽभवत् योजनानां सहस्राणि षष्टिं तु रघुनन्दन बिभिदुर्धरणीं वीरा
రసాతలమనుత్తమం ఏవం పర్వతసంబాధం జంబూద్వీపం నృపాత్మజాః ఖనంతో నరశార్దూల సర్వతః పరిచక్రముః తతో దేవాः స గంధర్వాः సాసురాः సహ పన్నగాः సంభ్రాంతమనసః సర్వే పితామహముపాగమన్ తే ప్రసాద్య మహాత్మానం విషణ్ణవదనాస్తదా ఊచుః పరమసంత్రస్తాः పితామహముపాగమన్ భగవన్ పృథివీ సర్వా ఖన్యతే సగరాత్మజైః బహవశ్చ మహాత్మానో హన్యంతే తలవాసినః అయం యజ్ఞహరోస్మాకం అనేనాశ్వోపనీయతే ఇతి తే సర్వభూతాని నిఘ్నంతి సగరాత్మజాః. ఇత్యార్షే శ్రీమద్ రామాయణే వాల్మీకీయే ఆదికావ్యే బాలకాండే ఏకోనచత్వారింశः సర్గः. శ్రీమద్ రామాయణే బాలకాండే చత్వారింశः సర్గः. కపిలదర్శనం. దేవతానాం వచః శ్రుత్వా భగవాన్ వై పితామహः ప్రత్యువాచ సుసంత్రస్తాన్ కృతాంతబలమోహితాన్. యస్యేయం వసుధా కృత్స్నా వాసుదేవస్య ధీమతః కాపిలం రూపమాస్థాయ ధారయత్యనిశం ధరాం తస్య కోపాగ్నినా దగ్ధా భవిష్యంతి నృపాత్మజాః. పృథివ్యాశ్చాపి నిర్భేదో దృష్ట ఏవ సనాతనః సగరస్య చ పుత్రాణాం వినాశో దీర్ఘజీవినాం. పితామహవచః శ్రుత్వా త్రయస్త్రింశదరిందమా దేవాః పరమసంహృష్టాః పునర్జగ్ముర్యథాగతం. సగరస్య చ పుత్రాణాం ప్రాదురాసీన్మహాత్మనాం పృథివ్యాం భిద్యమానాయాం నిర్ఘాతసమనిస్వనః. తతో భిత్వా మహీం సర్వే కృత్వా చాపి ప్రదక్షిణం సహితా సాగరాः సర్వే పితరం వాక్యమబ్రువన్. పరిక్రాంతా మహీ సర్వా సత్వవంతశ్చ సూదితాః దేవదానవరక్షాంసి పిశాచోరగకిన్నరాः. న చ పశ్యామహేష్వం తం అశ్వహర్తారమేవ చ కిం కరిష్యామ భద్రంతే బుద్ధిరత్ర విచార్యతాం. తేషాం తద్వచనం శ్రుత్వా పుత్రాణాం రాజసత్తమః సమన్యురబ్రవీద్వాక్యం సగరో రఘునందన. భూయః ఖనత భద్రం वो నిర్భిద్య వసుధాతలం అశ్వహర్తారమాసాద్య కృతార్థాశ్చ నివర్తథ. పితుర్వచనమాసాద్య సగరస్య మహాత్మనః షష్టిః పుత్రసహస్రాణి రసాతలమభిద్రవన్. ఖన్యమానే తతస్తస్మిన్ దదృశుః పర్వతోపమం దిశాగజం విరూపాక్షం ధారయంతం మహీతలం. సపర్వతవనాం కృత్స్నాం పృథివీం రఘునందన శిరసా ధారయామాస విరూపాక్షో మహాగజః. యదా పర్వణి కాకుత్స్థ విశ్రమార్థం మహాగజః ఖేదాచ్ఛాలయతే శీర్షం భూమికంపస్తదా భవేత్. తంతే ప్రదక్షిణం కృత్వా దిశాపాలం మహాగజం మానయంతో హి తే రామ జగ్ముర్భిత్వా రసాతలం. తతః పూర్వాం దిశం భిత్వా దక్షిణాం బిబిధుః పునః. దక్షిణస్యామపి దిశి దదృశుస్తే మహాగజం మహాపద్మం మహాత్మానం సుమహత్ పర్వతోపమం. శిరసా ధారయంతం తే విస్మయం జగ్మురుత్తమం. తతః ప్రదక్షిణం కృత్వా సగరస్య మహాత్మనః షష్టిః పుత్రసహస్రాణి పశ్చిమాం బిభిదుర్దిశం. పశ్చిమాయామపి దిశి మహాంతమచలోపమం దిశాగజం సౌమనసం దదృశుస్తే మహాబలాః.
తం తే ప్రదక్షిణం కృత్వా పృష్ట్వా చాపి నిరామయం ఖనంతసముపక్రాంత దిశం హైమవతీం తతః ఉత్తరస్యాం రఘుశ్రేష్ఠ దదృశుర్హిమపాండరాం భద్రం భద్రేణ వపుషా ధారయంతం మహీమిమాం సమాలభ్య తతః సర్వే కృత్వా చైనం ప్రదక్షిణం షష్ఠిః పుత్రసహస్రాణి బిభిదుర్వసుధాతలం తతః ప్రాగుత్తరాం గత్వా సాగరాః ప్రథితాం దిశం రోషాదభ్యఖనన్ సర్వే పృథివీం సగరాత్మజాః ते तु सर्वे महात्मानो भीमवेगा महाबलाः ददृशुः कपिलं तत्र वासुदेवं सनातनं हयं च तस्य देवस्य चरिन्तम् अविदूरतः प्रहर्षमतुलं प्राप्ताः सर्वे ते रघुनन्दना पेतं हयहरं ज्ञात्वा क्रोधपर्याकुलेक्षणाः खनित्रलाङ्गलधरा नानावृक्षशिलाधराः अभ्यधावन्तसंक्रुद्धाः तिष्ठ तिष्ठेति चाब्रुवन् अस्माकं त्वं हि तुरगं यज्ञेयं हृतवानसि दुर्मेधस्त्वं हि सम्प्राप्तान् विद्धि न सगरात्मजान् श्रुत्वा तु वचनं तेषां कपिलो रघुनन्दन रोषेण महताविष्टो हुङ्कारमकरोत्तदा ततस्तेन प्रमेयेण कपिलेन महात्मना भस्मराशीकृताः सर्वे काकुत्स्थसगरात्मजाः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 40 सर्गः। श्रीमद् रामायणे बालकाण्डे 41 सर्गः। सगरयज्ञसमाप्तिः। पुत्रांश्चिरगतान् ज्ञात्वा सगरो रघुनन्दन नप्तारमब्रवीद्राजा दीप्यमानं स्वतेजसा शूरश्च कृतविद्यश्च पूर्वैस्तुल्योऽसि तेजसा पितॄणां गतिमन्विच्छ येन चाश्वोपवाहितः अन्तर्भौमानि सत्त्वानि वीर्यवन्ति महान्ति च तेषां त्वं प्रतिघातार्थं सासिं गृह्णीष्व कार्मुकम् अभिवाद्याभिवाद्यांस्त्वं हत्वा विघ्नकरानपि सिद्धार्थः सन्निवर्तस्व मम यज्ञस्य पारगः। एवमुक्तोऽंशुमान् सम्यक् सगरेण महात्मना धनुरादाय खड्गं च जगाम लघुविक्रमः सखा तं पितृभिर्मार्गम् अन्तर्भौमं महात्मभिः प्रापद्यत नरश्रेष्ठ तेन राज्ञाभिचोदितः दैत्यदानवरक्षोभिः पिशाचपतगोरगैः पूज्यमानं महातेजा दिशा गजमपश्यत सतं प्रदक्षिणं कृत्वा पृष्ट्वा चापि निरामयं पितॄन् सपरिपप्रच्छ वाजिहर्तारमेव च दिशा गजस्तु तच्छ्रुत्वा प्रत्याहांशुमतो वचः असमञ्जकृतार्थस्त्वं सहा स्वशीघ्रमेष्यसि तस्य तद्वचनं श्रुत्वा सर्वानेव दिशा गजान् यथाक्रमं यथा न्यायं प्रष्टुं समुपचक्रमे तैश्च सर्वैर्दिशापालैः वाक्यज्ञैर्वाक्यकोविदैः पूजितः सह यश्चैव गन्तासीत्यभिचोदितः तेषां तद्वचनं श्रुत्वा जगाम लघुविक्रमः भस्मराशीकृता यत्र पितरस्तस्य सागराः सदुःखवशमापन्नः त्वसमञ्जससुतस्तदा चुक्रोशपरमार्थस्तु वधात्तेषां सुदुःखितः यज्ञेयं च हयं तत्र चरन्तम् अविदूरतः
ददर्श पुरुषव्याघ्रो दुःखशोकसमन्वितः स तेषां राजपुत्राणां कर्तुकामो जलक्रियां सलिलार्धी महातेज न चापश्यत् जलाशयम् विसार्य निपुणां दृष्टिं ततो पश्यत् खगाधिपं पितॄणां मातुलं राम सुपर्णम् अनिलोपमं स चैवमब्रवीद्वाक्यं वैनतेयो महाबलः मा शुचः पुरुषव्याघ्र वधोऽयं लोकसम्मतः कपिलेन प्रमेयेण दग्धा हि मे महाबलाः सलिलं नार्हसि प्राज्ञ दातुमेषां हि लौकिकं गंगा हिमवतो ज्येष्ठा दुहिता पुरुषर्षभ तस्यां कुरु महाबाहो पितॄणां तु जलक्रियां भस्मराशीकृतान् एतान् प्लावये लोकपावनी तया क्लिन्नमिदं भस्म गंगया लोककान्तया षष्टिं पुत्रसहस्राणि स्वर्गलोकं नयिष्यति गच्छ चास्वं महाभाग तं गृह्य पुरुषर्षभ यज्ञं पैतामहं वीर संवर्तयितुमर्हसि सुपर्णवचनं श्रुत्वा सोंशुमानतिवीर्यवान् त्वरितं हयमादाय पुनरायान्महायशाः ततो राजानमासाद्य दीक्षितं रघुनन्दन न्यवेदयद्यथा वृत्तं सुवर्णवचनं तथा तच्छ्रुत्वा घोरसङ्काशं वाक्यमंशुमतो नृपः यज्ञं निर्वर्तयामास यथा कल्पं यथा विधि स्वपुरं चागमच्छ्रीमान् इष्टयज्ञो महीपतिः गंगायाश्चागमे राजा निश्चयं नाध्यगच्छत अकृत्वा निश्चयं राजा कालेन महता महान् 30 वर्षसहस्राणि राज्यं कृत्वा दिवङ्गतः इत्यार्षे श्रीमद् रामायणे आदिकाव्ये बालकाण्डे 41 सर्गः।